प्रवेशः प्रथमपाठः। बुद्धिमान् शिष्यः। काशीनगरे एकः पण्डितः वसति। पण्डितसमीपम् एकः शिष्यः आगच्छति। शिष्यः वदति, आचार्य, विद्याभ्यासार्थम् अहम् आगतः। पण्डितः शिष्यबुद्धिपरीक्षार्थं पृच्छति, वत्स, देवः कुत्र अस्ति? शिष्यः वदति, गुरो, देवः कुत्र नास्ति? कृपया भवान् एवं समाधानं वदतु। सन्तुष्टः गुरुः वदति, देवः सर्वत्र अस्ति। देवः सर्वव्यापी। त्वं बुद्धिमान्, अतः विद्याभ्यासार्थम् अत्रैव वस। प्रश्नలు. పండితः కుత్ర వసతి? పండితः కాశీనగరే వసతి. పండితः किमर्थं प्रश्नं पृच्छति? పండితः विद्याबुद्धिपरीक्षार्थं प्रश्नं पृच्छति. सन्तुष्टः गुरुः अन्ते किं वदति? सन्तुष्टः गुरुः अन्ते वदति, विद्याभ्यासार्थम् अत्रैव वस इति वदति. द्वितीयः पाठः। कथा। एकः काकः अस्ति। सः बहु तृषितः जलार्थं भ्रमति। तदा ग्रीष्मकालः। कुत्रापि जलं नास्ति। काकः कष्टेन बहु दूरं गच्छति। तत्र सः एकं घटं पश्यति। काकस्य अतीव सन्तोषः भवति, किन्तु घटे स्वल्पम् एव जलम् अस्ति। जलं कथं पिबामि इति काकः चिन्तयति। सः एकम् उपायं करोति। शिलाखण्डान् आनयति, घटे पूरयति, जलम् उपरि आगच्छति। काकः सन्तोषेण जलं पिबति, ततः गच्छति। कः बहु तृषितः? काकः बहु तृषितः। सः किमर्थं भ्रमते? सः जलार्थं भ्रमति। घटे किम् अस्ति? घटे स्वल्पं जलम् अस्ति। काकः किं चिन्तयति? काकः जलं कथं पिबामि इति चिन्तयति। घटे किं क्षिपति? घटे शिलाखण्डान् क्षिपति. तृतीयः पाठः। कथा। मूढः जम्बूकः। एकः जम्बूकः अस्ति। सः एकदा आहारार्थं वने भ्रमति। एकत्र सः द्राक्षालतां पश्यति। लतायाम् अनेकानि द्राक्षाफलानि सन्ति। तानि पक्वानि। जम्बूकः चिन्तयति, अद्य मम द्राक्षाफलानां भोजनम् इति। द्राक्षां लब्धुम् उपरि उत्पतति, किन्तु सः द्राक्षाफलानि न प्राप्नोति। जम्बूकः पुनः पुनः उत्पतति, तथापि फलानि न प्राप्नोति। जम्बूकः कुपितः भवति। सः तानि द्राक्षाफलानि दूषयति। द्राक्षाफलानि आम्लानि इति वदति। अनन्तरं स्वस्थानं गच्छति। जम्बूकः आहारार्थं कुत्र अटति? जम्बूकः आहारार्थं वने अटति। जम्बूकः किं पश्यति? जम्बूकः द्राक्षालतां पश्यति। लतायां कानि सन्ति? लतायाम् अनेकानि द्राक्षाफलानि सन्ति। जम्बूकः किं चिन्तयति? जम्बूकः चिन्तयति, अद्य मम द्राक्षाफलानां भोजनम् इति। जम्बूकः किं वदति? जम्बूकः द्राक्षाफलानि आम्लानि इति वदति. चतुर्थः पाठः। कथा। एकः वृद्धः आसीत्। सः क्षुधितः अभवत्। समीपे एकः आम्रवृक्षः आसीत्। वृद्धः आम्रवृक्षस्य समीपम् अगच्छत्। वृक्षे बहूनि फलानि अपश्यत्। सः अचिन्तयत्, अहं वृद्धः, मम शरीरे शक्तिः नास्ति। वृक्षः उन्नतः अस्ति। कथम् उपरि गच्छामि? कथं फलं प्राप्नोमि इति। वृक्षस्य उपरि वानराः आसन्। वृद्धः एकम् उपायम् अकरोत्। सः पाषाणखण्डान् स्वीकृत्य अक्षिपत्। वानराः कुपिताः अभवन्। ते फलानि अक्षिपन्।
वृद्धः तानि फलानि स्वीकृत्य सन्तोषेण अखादत्। कः क्षुधितः अभवत्? वृद्धः क्षुधितः अभवत्। वृद्धः वृक्षे कानि अपश्यत्? वृद्धः वृक्षे अनेकानि फलानि अपश्यत्। सः किम् अचिन्तयत्? सः अचिन्तयत्, अहं वृद्धः, मम शरीरे शक्तिः नास्ति। वृक्षः उन्नतः आसीत्। कथम् उपरि गच्छामि? कथं फलानि प्राप्नोमि इति। वानरः कानि अक्षिपन्? वानरः फलानि अक्षिपन्। कथा विद्यायाः महत्त्वम्। एकं नगरम् आसीत्। तत्र रामः सोमः इति मित्रद्वयम् आसीत्। रामः विद्याम् इच्छति, सोमः धनम् इच्छति। एकदा मित्रद्वयं विदेशम् आगच्छत्। रामः तत्र विद्याभ्यासम् अकरोत्, सोमः धनसम्पादनम् अकरोत्। अनेकानि वर्षाणि अगच्छन्। मित्रद्वयम् अपि स्वनगरम् आगच्छत्। मार्गे चोराः आगच्छन् सोमस्य धनम् आहरन्। अनन्तरं मित्रद्वयं नगरम् आगच्छत्। नगरे महाराजः आसीत्। सः मित्रद्वयम् अपश्यत्। अनन्तरं विद्यावन्तं रामम् आह्वयत्। त्वं मन्त्रिस्थाने तिष्ठ इति अवदत्। रामः मन्त्री अभवत्। सोमः विद्याविहीनः। सः जीवनार्थं रामस्य सेवकः अभवत्। रामः किम् इच्छति? रामः विद्याम् इच्छति। कः धनम् इच्छति? सोमः धनम् इच्छति। मित्रद्वयं कुत्र आगच्छत्? मित्रद्वयं विदेशम् आगच्छत्। रामः विद्याभ्यासम् अकरोत्। सोमः धनसम्पादनम् अकरोत्। राजा रामं किम् अवदत्? राजा रामं त्वं मित्रस्थाने तिष्ठ इति अवदत्। षष्ठः पाठः कथा दैवमेव परम्। एकः अहितुण्डिकः आसीत्। सः सर्पान् गृहीत्वा जीवनं करोति स्म। एकदा सः एकं सर्पम् आनयति, सर्पं पेटिकायां स्थापयति च। प्रतिदिनं सर्पस्य प्रदर्शनं करोति, जीवनं करोति। कदाचित् अहितुण्डिकः अन्यां ग्रामाम् अगच्छत्। तस्य पत्नी पुत्राः अपि आगच्छन्। सर्पः पेटिकायाम् एवं बद्धः आसीत्। 5 दिनानि अभवन्। अहितुण्डिकः न आगच्छत्। सर्पस्य आहारः एव नास्ति। सः पेटिकातः बन्दिः। गमनाय प्रयत्नम् अकरोत्। सः बुभुक्षितः आसीत्, अतः शक्तिः नास्ति। विफलम् अभवत्। तदा पेटिका समीपे एकः मूषकः आगच्छत्। सः पेटिकाम् अपश्यत्। पेटिकायां भक्षाणि सन्ति इति मूषकः अचिन्तयत्। रन्ध्रं करोमि इति सः निश्चयम् अकरोत्। अनन्तरं सः रन्ध्रं कृत्वा अन्तः प्रवेशम् अकरोत्। मूषकः सर्पस्य मुखे एव अपतत्। सर्पः मूषकम् अखादत्। तेन रन्ध्रेण एव बहिः आगच्छत्। अहो, सर्पस्य सौभाग्यं, मूषकस्य दौर्भाग्यम्। अहितुण्डिकः कुत्र अगच्छत्? अहितुण्डिकः अन्यां ग्रामाम् अगच्छत्। पेटिका समीपं कः आगच्छत्? पेटिका समीपम् एकः मूषकः आगच्छत्। कः कस्य मुखे अपतत्? मूषकः सर्पस्य मुखे अपतत्। सर्पः कम् अखादत्? सर्पः मूषकम् अखादत्। सप्तमः पाठः कथा न्यायश्रद्धा। पूर्वं सगरः नाम नृपः आसीत्। तस्य पत्नीद्वयम् आसीत्, किन्तु एकम् अपि पुत्रः न आसीत्। अतः सागरः दुःखितः अभवत्। अनन्तरं सः एकं मुनिवरः सेवितवान्। मुनिवरः सन्तुष्टः अभवत्। सः वरम् अयच्छत्। सागरस्य ज्येष्ठपत्नी एकं पुत्रम्
अलभत। तस्य नाम असमञ्जः। कनिष्ठपत्नी 60,000 पुत्रान् अलभत। कालः अतीतः, सर्वं पुत्राः अवर्धन्त। राजकुमारः असमञ्जः बहु दुष्टः आसीत्। सः विनोदार्थं नगरस्य अन्यान् बालान् जले क्षिपति स्म। म्रियमाणान् तान् दृष्ट्वा आनन्देन हसति स्म च। एवम् असमञ्जः अनेकान् बालान् अमारयत्। ततः जनाः दुःखितः अभवन्। ते नृपस्य समीपम् अगच्छन्। असमञ्जस्य दुराचारम् अवदन्। तदा नृपः सचिवान् आह्वयत्। पुत्रस्य विषयम् अवदत्। इदानीं किं करोमि इति तान् अपृच्छत्। सचिवाः अवदन्, प्रजापीडितः असमञ्जः भवता राज्यतः निष्कासितः भवतु इति। नृपः सचिवानां निर्णयम् अङ्गीकृतवान्। पुत्रम् अपि असमञ्जं सः निष्कासितवान्। अहो, न्याये नृपस्य श्रद्धा। अतः जनानाः वदन्ति त्यजेदेकं कुलस्यार्थ इति। नृपस्य नाम किम्? नृपस्य नाम सागरः। राजकुमारः कीदृशः आसीत्? राजकुमारः असमञ्जः बहु दुष्टितः आसीत्। जनाः किमर्थं दुःखितः अभवन्? राजकुमारः असमञ्जः विनोदार्थं नगरस्य अन्यान् बालान् जले क्षिपति स्म। ततः जनाः दुःखितः अभवन्। कः निर्णयम् अयच्छत्? नृपः निर्णयम् अयच्छत्। सज्जनाः किं वदन्ति? त्यजेदेकं कुलस्यार्थम् इति सज्जनाः वदन्ति।